विनाशिन्ये नमः। ॐ चन्द्रमण्डल शाङ्काशाय ॐ चन्द्रमण्डलवर्धिन्यै नमः। ॐ अणिमादिगुणोपेतायै नमः। ॐ सुस्पृहायै नमः। ॐ कामरूपिण्यै नमः। ॐ अष्टसिद्धिप्रदायै नमः। ॐ प्रौढायै नमः। ॐ दुष्टदानवघातिन्यै नमः। ॐ अनादिनिधनायै नमः। ॐ पुष्ट्यै नमः। ॐ चतुर्बाहवे नमः। ॐ चतुर्मुख्यै नमः। ॐ चतुःसमुद्रवशाननायै नमः। ॐ चतुर्वर्गफलप्रदायै नमः। ॐ कांशपुष्पप्रतीकांशायै नमः। ॐ शरत्कुमुदलोचनायै नमः। ॐ भूतभक्तभाविष्यायै नमः। ॐ शैलजायै नमः। ॐ शैलवासिन्यै नमः। ॐ वाममार्गवृतायै नमः। ॐ वामायै नमः। ॐ शिववामाघवशान्यै नमः। ॐ वामाचारप्रियायै ॐ तुष्ट्यै नमः। ॐ लोपामुद्रायै ॐ प्रबोधिन्यै नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ भूतभाविभाविन्यै नमः। ॐ मङ्गलायै नमः। ॐ सुशीलायै नमः। ॐ परमार्गप्रबोधिन्यै नमः। ॐ दक्षायै नमः। ॐ दक्षिणामूर्त्यै नमः। ॐ सुदक्षायै नमः। ॐ हरिप्रियायै नमः। ॐ योगिन्यै नमः। ॐ योगनिद्रायै नमः। ॐ योगध्यान शालिन्यै नमः। ॐ योगपट्टधरायै नमः। ॐ नमः। ॐ मुक्तानापरपरमाङ्गतये नमः। ॐ नरसिंह्यै नमः। ॐ सुजन्मने नमः। ॐ त्रैवर्गफलदायिन्यै नमः। ॐ धर्मदायै नमः। ॐ धनदायै नमः। ॐ कामदायै नमः। ॐ मोक्षदायै नमः। ॐ धृतये नमः। ॐ साक्षिण्यै नमः। ॐ क्षणदायै नमः। ॐ आकाङ्क्षायै नमः। ॐ दक्षजाय।